ध्याये नेत्रं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पूजलाङ्गं पुरुषमिकपराव्रीटिहस्तं वसानं पद्मासीनं सुमन्त्रात्स्तूत अमरगणे प्राज्ञकृतिं वसानं विश्वेद्यं विश्वबीजं निखिलभयकरणं पंसव्यक्तं त्रिनेत्रम्। ॐ नमः शिवाय, ॐ नमः शिवाय, नमः शिवाय, नमः शिवाय, नमः शिवाय, नमः शिवाय, नमः शिवाय। ॐ एतदपाद्यानुकल्पितपाद्यजलम् ॐ नमः शिवाय। अर्घानुकल्पित अर्घजलम् ॐ नमः शिवाय। स्नानीयजलम् ॐ नमः शिवाय, ॐ नमः शिवाय, नमः शिवाय। ॐ स्ताय पक्षं विक्रमस्ताय पक्षं विकरजत आसनाय नमः। एतद्रजत आसनं ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्युमुक्षीयमामृतात्। ॐ नमः शिवाय, ॐ नमः शिवाय। ॐ स्वागतं ते सुस्वागतम्, ॐ स्वागतं ते सुस्वागतम्। ॐ स्ताय पक्षं विकमस्ताय पक्षं विक। एतद् सन्नमादेवतामनुपर्कराय नमः। एतद् सन्नमादेवतामनुपर्कम् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्युमुक्षीयमामृतात्। ॐ नमः शिवाय, नमः शिवाय। पुनरासमनं जलम् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्युमुक्षीयमामृतात्। ॐ नमः शिवाय, नमः शिवाय। ॐ स्ताय पक्षं विकमस्ताय पक्षं विक। एतद् जाबलभ्यां बृहस्पतिदेवतापस्ताय नमः। जाबलभ्यां बृहस्पतिदेवतापस्तम् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्युमुक्षीयमामृतात्। ॐ नमः शिवाय, नमः शिवाय। विस्तुरं तच्छदुमध्य श्रीसुजगत्या श्रावणमासि कर्कटराशि स्थिति भास्करे कृष्णपक्षे पञ्चमान्तिथौ काश्यपऋषि गोत्रस्य दिगन्त काश्यप नानारिস্থ হুবাহুবি দোষ নিবৃত্তি কামনয়া শ্ৰী শ্ৰী শিৱ দেৱতা সুপ্ৰীতি কামনয়া যাবলভ্যাং বৃহস্পতি দেৱতা বস্ত অৰ্পিত কাশ্যপ ঋষি গোত্ৰস্য শ্ৰী ধৰ্মেন্দ্ৰ দেৱ শৰ্মণ যথোক্তেন বিধানেন তুভ্যমহং সমৰ্পিতम्। आसमनं जलम् त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्युमुक्षीयमामृतात्। ॐ नमः शिवाय। फर्कं विक। एतद् आभरणाय नमः। एतद् आभरणं त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्युमुक्षीयमामृतात्। ॐ नमः शिवाय। आसमनं जलम् त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्युमुक्षीयमामृतात्। ॐ नमः शिवाय, नमः शिवाय, नमः शिवाय, नमः शिवाय। ॐ स्ताय पक्षं विकमस्ताय पक्षं विक। एतद् गन्धर्वदेवता धूपाय नमः। एतद् गन्धर्वदेवता धूप ॐ वनस्पति रसदपन्न गन्धादि समनहर आभ्रिवं धूपे देवते गिरिजनाम्। ॐ वनस्पति रसदपन्न गन्धादि समनहर आभ्रिवं धूपे देवते गिरिजनाम्। ॐ स्ताय पक्षं विकमस्ताय पक्षं विकमस्ताय पक्षं विक। एतद् अग्निदेवता घृतप्रदीपाय नमः। एतद् घृतप्रदीपम् ॐ अग्निज्योति रविज्योति सन्ध्याज्योति तथैव च ज्योतिषामूर्ति दीपे प्रतिगीयताम्। ॐ अग्निज्योति रविज्योति सन्ध्याज्योति तथैव च ज्योतिषामूर्ति दीपे प्रतिगीयताम्। ॐ अग्निज्योति रविज्योति सन्ध्याज्योति तथैव च ज्योतिषामूर्ति दीपे प्रतिगीयताम्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्युमुक्षीयमामृतात्। ॐ नमः शिवाय, ॐ नमः शिवाय, नमः शिवाय। ॐ स्ताय पक्षं विकमस्ताय पक्षं एतद् गन्धपुष्प ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्युमुक्षीयमामृतात्। ॐ नमः शिवाय। एतद् ससन्दनं बिल्वपत्रम् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्युमुक्षीयमामृतात्। ॐ नमः शिवाय। एतद् ससन्दनं दुर्वादलपत्रम् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्युमुक्षीयमामृतात्। ॐ नमः शिवाय, नमः शिवाय, नमः शिवाय, नमः शिवाय। एतद् ससन्दनं तुलसीपत्रम् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्युमुक्षीयमामृतात्। ॐ नमः शिवाय। शिवाय आसमनञ्जनमुद्यम्बकं सुगन्धिं शिवरत्नम् उर्वारुकमिव वन्दनात् मृत्युं ॐ नमः शिवाय नमः शिवाय नमः शिवाय नमः शिवाय। ॐ अस्ताय पञ्चमुखमस्ताय पञ्चमुखमस्ताय पञ्चमुख एतत् नानाफलमूलसहित आमन्न भाग विष्णुदेवतानो विद्याय नमः। एतत् नानाफलमूलसहित आमन्न भाग विष्णुदेवतानो विद्यम्। ॐ द्यम्यकं ददामोहे सुगन्धिं शिवरत्नम् उर्वारुकमिव वन्दनात् मृत्युं श्रियमावृतात् नमः शिवाय। ॐ अस्ताय पञ्चमुखमस्ताय पञ्चमुख एतत् सुरेश्वरदेवता सपन्नखण्डताम्बूलाय नमः। एतत् सपन्नखण्डताम्बूलम् ॐ त्र्यम्बकं ददामहे सुगन्धिं शिवरत्नम् उर्वारुकमिव वन्दनात् मृत्युं श्रियमावृतात् नमः शिवाय। शिवदेवता त्वमहं वन्दे लोकराजोक्ता। ॐ नमः शिवाय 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 नमः शिवाय। ॐ गुज्जाति गुजगप्तं गृहणास्कृतं जपं सिद्धो भवतु मे देव तत्प्रसादयात्। ॐ महेश्वराय नमः। जज्जनि घण्टा मातर स्वाहा। ओंकारं बिन्दुं संयुक्तं ज्ञान्ति सुखिनः कामदं चैव ओंकाराय नमो नमः। न जातं नैव क्षरुजस्य न विद्यते न मन्ति देवता सर्वनोकाराय नमो नमः। महादेवं महतमानं महायोगेश्वरं हरं महापापं हरं देवं वकाराय नमो नमः। शिवसन्तजगन्नाथो लोकानुपहरकं शिवमेक परं ब्रह्म श्रीकाराय नमो नमः। वामनं वृषभो वासुदेकण्ठवचनं वामे शक्तिधरं देवं वकाराय नमो नमः। दत्त दत्त जगन्नाथ जगद्रीप महेश्वर जगत्कट्टा जगद्धट्टा जकाराय नमो नमः। दक्षिणमिदं स्तोत्रं जपोते शिवसान्निधो इहलोके भुवं वायवं गुणमुन्नतम् इति शिवस्तोत्रं सम्पूर्णम्। ॐ नमः शिवाय विश्वरूपाय विष्णुवे शिवरूपिणे अनादिजगदीशाय च नमो हरे। ॐ बुं काशीनाथ वैद्यनाथ भोलानाथ विश्वेश्वर बाबा। ॐ मा दुर्गा देव्यै नमः। ॐ मा दुर्गा देव्यै नमः। ॐ मा दुर्गा देव्यै नमः। ॐ मा दुर्गा देव्यै। जयन्ति मङ्गला काली भद्रकाली कपालिनी दुर्गा शिवे क्षमादात्री सदा। कति दिवस?